अथ श्री पृथ्वी गीता द्वादशोऽध्यायः। पृथ्वी भक्तियोगः। मानव उवाच एवं सततयुक्ता ये त्वां भजन्ति जगदम्बिके प्रेम भाव समायुक्ताः के ते श्रेष्ठा मतास्तव ये च केवल पूजायां नित्यं युक्ता भवन्ति ते तेषां मध्ये कवयेषित प्रिय भक्तो महीतले। पृथ्वी माता उवाच यो मां मातरमित्येव सर्वभूतेषु पश्यति समे भक्ततमो लोके नात्र कार्या विचारणा न केवलं नमस्कारः न पुष्पैर्न च दीपकैः भक्तिरे भवति मे पुत्र कर्मणा प्रेमयुक्तया यो जलं रक्षति श्रद्धया वे वनं परिपालयेत् यो जीवेषु दयां कुर्यात् समे भक्तः प्रियो मतः अन्नस्य नाशनं त्यक्त्वा जलस्याप्यवमाननं प्रकृतेः सम्मानकर्ता भक्त इत्यभिधीयते अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहंकारः समे भक्तः प्रियः सदा क्षमावान् सत्यसंकल्पः शान्तचित्तो जितेन्द्रियः लोककल्याणे निरतः समे भक्तो विशिष्यते यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षामर्षे भयक्रोधैर्मुक्तः समे प्रियः सदा समशत्रौ च मित्रे च तथा मानापमानयो सुख दुःखेषु समबुद्धिः समे भक्तः प्रियः सदा निन्दास्तुल्यो समो भूत्वा लोभ मोह विवर्जितः धर्म मार्गे स्थितो नित्यं समे भक्तो विशिष्यते यः पश्यति मदीयं रूपं नद्यां पर्वत शृंगके वृक्षे पुष्पे च पक्षो च तस्य भक्तिर्दृढा मता यः सेवते प्रतन् भक्त्या मातरं च विशेषतः गुरून् वृद्धान् च मान्याश्च समे भक्तः सुदुर्लभः बालानां संरक्षणे युक्तः दुर्बलानां हिते रतः पीडितानां सहायश्च समे भक्तो महाप्रियः स्वार्थत्यागेन यो नित्यं परहितमुपाचरेत् मदीयं हृदयं तस्य निवस्यत्येव सर्वदा न जातिर्न कुलं तस्य न भाषा न च संपदा भक्तेर्मूलं शुद्धभावो नान्यं किंचित् कारणम् यः पृथ्वी मातरं ज्ञात्वा विश्वं कुटुम्बमिच्छति भ्रातृभावेन सर्वत्र समे भक्तः परो मतः ज्ञानयुक्ता च या भक्तिः कर्मयुक्ता च या शुभा तयोः समन्वयः श्रेष्ठो मम धर्मस्य लक्षणम् अतः पुत्रा सदा युक्ता सत्यप्रेमे दयान्विता भजन्तु मां कर्मयोगेन न केवलवचोभिः एतु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धानां मत्परमां भक्तास्तेतीव मे प्रियाः। इति श्री पृथ्वी गीतायां पृथ्वी भक्ति योगो नाम द्वादशोऽध्यायः। ओम धरादेव्यै नमः। ओम धरादेव्यै नमः। ओम धरादेव्यै नमः।